संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतं। मम नाम रमेश कुमार पाण्डेयः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य कुलपतिः। अद्य अस्मिन् पाठे वयं ध्वन्यालोकस्य षष्ठकारिकातः त्रयोदशकारिकां यावत् व्याख्यानं कुर्मः। अस्मिन् पाठे ये पाठ्यविषयाः सन्ति तेषु आदौ प्रस्तावना, अनन्तरं सरस्वती प्रतिभाविशेषम् अभिव्यनक्ति, प्रतीयमानार्थस्य सद्भावसाधनं, प्रतीयमानार्थाभिव्यक्तिक्षमौ शब्दार्थौ महाकवेः प्रतिभिज्ञेयौ, दीपशिखावाप्तियत्नवत् वाच्यार्थे यत्नोपेक्षते, यथा पदार्थमाध्यमेन वाक्यार्थ प्रतीयते तथैव वाच्यार्थप्रतीतिपूर्विका व्यङ्ग्यार्थस्य प्रतिपत्तिः। पदार्थवाक्यार्थबोधन्यायेन तत्त्वार्थदर्शिन्यां बुद्धौ प्रतीयमानार्थः झटित्येवावभासते। ध्वनिस्वरूपं, ध्वनिविरोधिमतखण्डनं, प्रथमाभाववादमतखण्डनम् अर्थात् अलङ्कारादिषु ध्वनेरन्तर्भावः न संभवति। द्वितीयाभाववादमतखण्डनं, तृतीयाभाववादमतखण्डनं, ध्वनेः समासोक्त्यादिस्फुटव्यङ्ग्यार्थयुक्तेषु अलङ्कारेषु अन्तर्भावप्रतिषेधः, ध्वनेर्वाच्यस्य च प्राधान्याप्राधान्यविवेकः आदौ प्रस्तावना प्रस्तूयते। अत्र षष्ठकारिकातः त्रयोदशीं यावत् विवेचनं प्रस्तूयते। प्रथमं, त्रयोदश्यां कारिकायां ध्वनिस्वरूपं प्रतिपाद्य ध्वनेः अभाववादः, तदन्तरभाववादः, अलक्षणीयतावादश्च निरस्तीकृताः। समासोक्त्यादि अलङ्काराणाम् उदाहरणानि प्रस्तूय ध्वनेः तेभ्यः पार्थक्यं संसाध्य तेषु प्रतीयमानार्थस्य स्थितिः अपि प्रदर्शिता। काव्यहेतौ प्रतिभाव्युत्पत्त्यभ्यासानाम् इति हेतुत्रयस्य उल्लेखः प्रायशः आचार्यैः क्रियते। भामहादिभिः प्रतिपादितत्वात् अत्र आनन्दवर्धनः अस्मिन् सन्दर्भे स्वतन्त्रतया विचारं न करोति, किन्तु षष्ठ्यां कारिकायां प्रतीयमानस्फुटीकरणे काव्याधिकरणं सरस्वती काव्याह्लादञ्चालोकसामान्यं मनुते। वस्तुतः प्रतीयमानः अर्थ एव लोकोत्तराह्लादको भवति, यो रसादिवस्त्वालङ्काररूपेण ध्वन्यालोके विवेचितः। तेषु रसादेः प्रामुख्यम्। अस्यां कारिकायाम् अलोकसामान्यं प्रतिभाविशेषं महाकवीनां सरस्वती अभिव्यनक्ति इति प्रतिपादयति। सरस्वती स्वादु तदर्थवस्तु निष्यन्दमाना महतां कवीनाम् अलोकसामान्यमभिव्यनक्ति परिस्फुरन्तं प्रतिभाविशेषं। स्वादु तत् अर्थवस्तु तत्त्वं व्यङ्ग्यमर्थं निष्यन्दमाना प्रश्नुवाना प्रतिभाशालिनां महाकवीनां सरस्वती लोकोत्तरह्लादजनयित्री वाक् परिस्फुरन्तं परितः स्फुरन्तम् अत्यन्तं भासमानं प्रतिभाविशेषं प्रज्ञाविशेषं। स्मृतिरतीत विषया मतिरागामि गोचरा, बुद्धिस्तात्कालिकी गेया, प्रज्ञा त्रैकालिकी मता इति नवनवोन्मेषशालिनी प्रज्ञा प्रतिभा मता इत्येव अभिनवगुप्तपादाचार्यस्य गुरुणा भट्टतौतेन प्रोक्तम्। अपूर्ववस्तुनिर्माणक्षमा प्रज्ञा, तस्याः विशेषः रसावेशवैषद्य काव्यनिर्माणक्षमत्वम् इत्यर्थः। तं प्रतिभाविशेषम् अभिव्यनक्ति, व्यक्तीकरोति, सूचयति। येन प्रतिभाविशेषेण हेतुना अतिविचित्रकविपरम्परावाहिनी अत्यद्भुतकविपरिपाटीमये संसारे काव्यसर्जनजगति कालिदासप्रभृतयः द्वित्राः द्वौ वा त्रयो वा पञ्चशा पञ्च वा षड् वा महाकवयः महाकविव्यपदेशभाजो भवन्ति। यथा वक्षते व्यङ्ग्यव्यञ्जकाभ्याम् एव सुप्रयुक्ताभ्यां महाकवित्वलाभो महाकवीनां न वाच्यवाचकरचना मात्रेण इति।
काव्यस्य प्रतीयमानस्य स्थितिं निरूप्य सप्तम्यां कारिकायाम् इदञ्च अपरं प्रतीयमानस्य अर्थस्य सद्भावसाधनं प्रमाणम् इति वक्ति। शब्दार्थशासनज्ञानमात्रेणैव न वेद्यते, वेद्यते स तु काव्यार्थतत्त्वज्ञैरेव केवलं। शब्दार्थशासनज्ञान शब्दश्च अर्थश्चेति शब्दार्थौ तयोः शासनं शास्त्रं व्याकरणादिज्ञानं तस्य ज्ञानेन ज्ञानमात्रेण स काव्यस्य सारभूतः प्रतीयमानः अर्थो न ज्ञायते। स केवलं काव्यार्थतत्त्वज्ञैः काव्यमर्मज्ञैः एव ज्ञायते। यथा सिद्धान्तदिशा शास्त्रं ये जानन्ति किन्तु तत्प्रयोगे नाभ्यस्ताः ते स्वरश्रुति इत्यादि स्वरूपावबोधे न क्षमाः, तथैव तत्त्वार्थभावनाविमुखानां कृते प्रतीयमानार्थः अगोचरो भवति। एवं वाच्यवाचकव्यतिरेकिणो व्यङ्ग्यस्य सद्भावं प्रतिपाद्य प्राधान्यं तस्य एव दर्शयति। सोऽर्थस्तद्व्यक्तिसामर्थ्ययोगी शब्दश्च कश्चन यत्नतः प्रतिभिज्ञेयौ तौ शब्दार्थौ महाकवेः। उक्तासु कारिकासु सोदाहरणं स्वरूपभेदेन विषयभेदेन भिन्नसामग्रीभेदेन प्रतीयमानार्थस्य व्यङ्ग्यस्य सत्तां प्रतिपाद्य प्रतीयमानार्थं तद्व्यक्तिसामर्थ्ययोगिनं च शब्दं प्रति महाकवीन् प्रेरयन् आचार्यो वक्ति। सः अर्थः इति। स व्यङ्ग्यः अर्थः तस्य या व्यक्तिः प्रकाशनं तत्र यत् सामर्थ्यं व्यञ्जनाव्यापारः तेन योगः सम्बन्धः अस्ति यस्य इति तादृशः कश्चन व्यञ्जकः शब्दः इति तौ शब्दार्थौ महाकवेः इत्यत्र सम्बन्धसामान्ये षष्ठीत्यनेन कालिदासादीनां प्रयुक्तौ तादृशौ शब्दार्थौ अथवा महाकविना यो महाकवित्वं वाञ्छति तेन यत्नतः प्रयासपूर्वकम् उक्तप्रकारकौ शब्दार्थौ प्रतिभिज्ञेयौ परिचेतव्यौ। ज्ञातस्य एव विशेषरूपेण अनुसन्धानं प्रत्यभिज्ञानम् अर्थात् वाच्यवाचकरूपेण ज्ञातयोः अपि अर्थशब्दयोः व्यङ्ग्यव्यञ्जकरूपेण ज्ञानं कर्तव्यम् इति। इदानीं व्यङ्ग्यव्यञ्जकयोः प्राधान्येपि यद् वाच्यवाचकावेव प्रथमम् उपादतते कवयः तदपि युक्तमेवेत्याह। आलोकार्थी यथा दीपशिखायां यत्नवान् जनः तदुपायतया तद्वदर्थे वाच्ये तदादृतः। आलोकः प्रकाशः अथवा आलोकनम् आलोकः वनिता वदनारविन्द अवलोकनम् इति लोचनकारः। तस्य अर्थी प्रकाशाभिलाषी जनाः तदुपायतया तस्य आलोकस्य प्राप्तेः उपायतया साधनत्वेन दीपशिखायां दीपस्य शिखायोजनायां सः उद्यमो भवति। दीपशिखां विना आलोकोपलब्धिः असम्भवा। तद्वत् तस्मिन् वाच्यार्थयोजनाविषये आदृतः सादरो व्यङ्ग्यम् अर्थं प्रतिपिपादयिषुः कविः वाच्यार्थे वाच्यार्थयोजनाविषये प्रयत्नवान् भवति। व्यङ्ग्यार्थः सहृदये अनुभूतः स्यात् एतादृशं वाच्यार्थयोजनया कविः यतताम्। यथा पदार्थद्वारेण वाक्यार्थः सम्प्रतीयते वाच्यार्थपूर्विका तद्वत् प्रतिपत्तस्य वस्तुनः। यथा हि पदार्थद्वारेण वाक्यार्थावगमः तथा वाच्यार्थप्रतीतिपूर्विका व्यङ्ग्यार्थस्य प्रतिपत्तिः। यथा वाक्यार्थबोधे पदार्थबोधः कारणं भवति तथैव व्यङ्ग्यार्थबोधे वाच्यार्थबोधः कारणं भवति। इदानीं वाच्यार्थप्रतीतिपूर्वकत्वे अपि तत्प्रतीतेः व्यङ्ग्यस्य अर्थस्य प्राधान्यं यथा न लुप्यते तथा दर्शयति। स्वसामर्थ्यवशेनैव वाक्यार्थं प्रतिपादयन् यथा व्यापारनिष्पत्तौ पदार्थो न विभाव्यते यथा स्वसामर्थ्यवशेनैव वाक्यार्थं प्रकाशयन्यपि पदार्थो व्यापारनिष्पत्तौ न भाव्यते विभक्ततया। सम्प्रति
तस्य पदार्थस्य प्रतीतिः यद्यपि वाक्यार्थस्य प्रतीतेः पूर्वं भवति, तथापि तस्य पदार्थस्य स्वसामर्थ्येन अर्थात् आकांक्षा योग्यता सन्निधि साहाय्येन वाक्यार्थस्य निष्पत्तिं कुर्वाणः तस्य बोधकार्थस्य निष्पत्तौ विभक्तरूपेण न प्रतीयते, अपितु तस्मिन्नेव अर्थे लीनो भवति। तद्वत् सचेतसां सोऽर्थो वाच्यार्थविमुखात्मनां बुद्धौ तत्त्वार्थदर्शिन्यां झटित्येवावभासते। तद्वत् पदार्थवाक्यार्थावबोधन्यायेन सः प्रतीयमानार्थः अपि वाच्यविमुखात्मनां वाच्यार्थात् विमुखः चमत्कारानुभूतिविरहात् अपरीक्षात्मा तेषां एवं भूतानां सचेतसां सहृदयानां तत्त्वार्थदर्शिन्यां काव्यमर्मग्राहिण्यां बुद्धौ मतौ झटिति एव शीघ्रमेव वाच्यार्थात् अनन्तरम् एव वाच्यसमकालमेव अवभासते, बोधविषयो भवति। एवं द्वितीयकारिकातः द्वादशीं कारिकां यावत् ध्वनेः भूमिकां निर्माय व्यङ्ग्यार्थस्य सत्तां प्रतिपाद्य ध्वनिस्वरूपं प्रतिपादयति। एवं वाच्यव्यतिरेकिणो व्यङ्ग्यार्थस्य सद्भावं प्रतिपाद्य प्रकृतोपयोजयन्नाह। यत्रार्थः शब्दो वा तमर्थमुपसर्जनीकृतस्वार्थौ व्यङ्क्तः काव्यविशेषः स ध्वनिरिति सूरिभिः कथितः। यत्रार्थो वाच्यविशेषः वाचकविशेषः शब्दो वा तमर्थं व्यङ्क्तः स काव्यविशेषो ध्वनिरिति। यत्र काव्यविशेषे अर्थो वाच्यार्थः शब्दो वाचकश्च स्वशब्दात्मवाचकः स्वश्च अर्थश्चेति स्वार्थौ उपसर्जनीकृतौ अप्रधानीकृतौ स्वार्थौ याभ्यां तौ यथाक्रमम् अर्थः अप्रधानीकृतस्वात्मा गुम्फीकृतस्वरूपो वा शब्दश्च अप्रधानीकृत अभिधेयः। तमर्थं प्रतीयमानार्थो द्वितीयकारिकातः द्वादशीं कारिकां यावत् निरूपितः। तं व्यङ्क्तः व्यञ्जनया प्रकाशयतः। द्विवचनप्रयोगेण सर्वत्र शब्दार्थयोः द्वयोः ध्वननं व्यापारः सूच्यते। व्यञ्जनक्रियायां शब्दार्थौ द्वावपि कर्तृत्वेन समन्वितौ इत्यर्थः। स काव्यविशेषः काव्यं च तद्विशेषश्चेति विशिष्टं काव्यम् इत्यर्थः। सूरिभिः काव्यतत्त्वार्थदर्शिभिः ध्वनिरिति कथितः अभिहितः। वृत्तौ यत्रार्थो वाच्यविशेषः न तु वाच्यमात्रम्, एवमेव शब्दो वाचकविशेषः न तु शब्दमात्रम्। यथोक्तम् अष्टम्यां कारिकायां तद्व्यक्त्यसामर्थ्ययोगी शब्दश्च कश्चन न शब्दमात्रमिति। तात्पर्यमिदं यत् काव्यसामान्ये यावान् अर्थसहायः शब्दविशेषरूपः शब्दसहायो वा अर्थविशेषरूपः अंशः प्राधान्येन व्यङ्ग्यम् अर्थं व्यनक्ति, सः अंशः ध्वनिः इत्युच्यते। स च सर्वस्य तस्य सामान्यकाव्यस्य आत्मा भवति। एवं च वर्णपदवाक्य प्रबन्ध प्रकृति प्रत्ययादि अनन्तभेदभिन्नः ध्वनिः काव्यविशेषरूपः सन् काव्यसामान्ये सोपस्थित्या जीवितसञ्चारम् इव कुर्वन् तत्रात्मपदवीं धारयति। अस्याः कारिकायाः वृत्तिः तावदेव। अनेन वाच्यवाचकचारुत्वहेतुभ्यः उपमादिभ्यः अनुप्रासादिभ्यश्च विभक्त एव ध्वनेः विषयो दर्शितः। प्रथमम् अभाववादिमतं निरस्यति। यद्यप्युक्तं प्रसिद्धप्रस्थानातिक्रमणो मार्गस्य काव्यहानेः ध्वनिः नास्ति इति तदप्ययुक्तं। यतो लक्षणकृताम् एव स केवलं न प्रसिद्धः, लक्ष्ये तु परीक्षमात्रो स एव सहृदयाह्लादकारित्वं ततः अन्यच्चित्रमेव इति अग्रे दर्शिष्यामः। यद्यप्ययुक्तं कामनीयकम् अनतिवर्तमानस्य तस्य उक्तालङ्कारादिप्रकारेषु अन्तर्भावः इति तदपि असमीचीनं। वाचकमात्राश्रेणी प्रस्थाने
व्यंग्य व्यंजक समाश्रयेण व्यवस्थितस्य ध्वनेः कथम अंतर्भावः वाच्यवाचक चारुत्व हेतवो हि तस्य अंगभूताः सत्वंगिरूप एवेति प्रतिपादयिष्यमाणत्वात् परिकर श्लोकश्चात्र व्यंग्य व्यंजक संबंध निबंधनतया ध्वनेः वाच्यवाचक चारुत्व हेत्वन्तः पातिताकुतः। अत्र शब्दार्थयोः अप्राधान्य कथनेन व्यंग्यार्थस्य च व्यंजक कथनेन वाच्यवाचक चारुत्व हेतवः उपमा अनुप्रासादि कथनेन ध्वनेः क्षेत्रं पृथगेव सिद्ध्यति। यतो हि ध्वनिः वाच्यवाचकौ अप्रधानीकृत्य व्यंग्यं च प्रधानीकृत्य स्थितो भवति, किन्तु उपमानुप्रासादि अलङ्काराः वाच्यवाचकौ प्रधानीकृत्य भवन्ति। अत्र लोचनकारेणोक्तं गुणालङ्काराणां वाच्यवाचकभावप्राणत्वात् अस्य च तत् अन्य व्यंग्य व्यंजकभावसारत्वात् नास्य तेषु अंतर्भावः। एवं तद्व्यतिरिक्तः कोऽयं ध्वनिः नाम इति प्रथमम् अभाववादी मतं निराकृतं। द्वितीयमपि अभाववादी मतं निरस्यति। यद्यप्युक्तं तदपि असमीचीनं, यतो लक्षणकृतां काव्यलक्षणविधायिनाम् एव केवलं स ध्वनिः न प्रसिद्धः। लक्ष्ये रामायणमहाभारतादि काव्यरूपे तु परीक्षमाणे सति स एव ध्वनिरेव वस्तुतः सहृदयह्लादकं काव्यतत्त्वं। ततः अन्यत् तस्मात् ध्वनेः अन्यत् तत्काव्यमेव न भवति, तत्तु चित्रमुच्यते। तदग्रे दर्शिष्यामः। यथा प्रधानगुणभावाभ्यां व्यङ्ग्यस्येवं व्यवस्थिते उभे काव्ये ततोऽन्यत् यत् तच्चित्रमभिधीयते इति। अथ तृतीयमपि अभाववादिमतं निरस्यति। यद्यप्युक्तं कामनीयकम् अनतिवर्तमानस्य तस्य उक्तालङ्कारादिप्रकारेषु अन्तर्भावः इति तदपि असमीचीनं। वाच्यं वाचकञ्च एवम् आश्रित्य विद्यमाने अलङ्कारादिरूपे प्रस्थाने केवलं व्यङ्ग्यम् अर्थं व्यञ्जकं शब्दं च आश्रित्य व्यवस्थापितो ध्वनिः कथमपि न अन्तर्भवितुम् अर्हति भिन्नाश्रयत्वात्। पुनश्च योऽपि एते वाच्यवाचकचारुत्वहेतवः अलङ्कारादयः प्रसिद्धाः तेऽपि तस्य ध्वनेः काव्यस्य अङ्गभूताः अवयवभूताः उपकारकाः न तु तदेकरूपाः ध्वनिस्वरूपा एवेति। सध्वनिः तु अङ्गिरूप एव इति प्रतिपादयिष्यतेऽत्र परिकरश्लोकः। व्यङ्ग्यव्यञ्जकसम्बन्ध निबन्धनतया ध्वनेः वाच्यवाचकचारुत्व हेत्वन्तः पातिता कुतः। व्यङ्ग्यव्यञ्जकसम्बन्धेन निबन्धनं व्यवस्थितिः, अतः तादृशस्य ध्वनेः वाच्यवाचकचारुत्वहेतुषु अलङ्कारेषु अन्तः पातिता अन्तर्भावः कुतो भवितुमर्हति। अलङ्कारेषु उपमानुप्रासादिषु व्यङ्ग्यार्थस्य वैषद्येन अप्रतीतिः। स अलङ्कारविशेषो नाम तत्र ध्वनिः मा भूत्, किन्तु समासोक्त्यादिषु स्फुटतया प्रतीतिः अस्ति। तेषु ध्वनेः अन्तर्भावो दुर्वार एव, अतः तन्निराकरणाय ध्वनिलक्षणं प्रोक्तम्। उपसर्जनीकृतस्वार्थौ इति। यत्र काव्ये अर्थो गुणीकृतः अप्रधानीकृतः आत्मा स्वरूपं येन स तथा भूतः। आत्मा इत्यनेन स्वशब्दस्य अर्थो व्याख्यातः इति लोचनकाराः। प्रायः स्वरूपार्थे स्वभावार्थे ध्वनिकारेण आत्मशब्दः प्रयुक्तः। अर्थो गुणीकृतात्मा गुणीकृताभिधेयः शब्दो वा यत्र अर्थान्तरं व्यनक्ति स ध्वनिः इति। व्यङ्ग्यप्राधान्ये हि ध्वनिः न चैतत्समासोक्त्यादिषु विद्यते। समासोक्त्यादौ व्यङ्ग्यार्थो भवति, किन्तु तस्य प्राधान्यं न भवति। अत्र समासोक्तौ वाच्यार्थः समुपकृतः, अतो न ध्वनेः प्राधान्यं। व्यङ्ग्यस्य प्राधान्यं विना ध्वनिः न भवति। समासोक्तौ तावत्
उपोढरागेण विलोलतारकं तथा गृहीतं शशिना निशामुखं यथा समस्तं तिमिरांशुकं तया पुरोऽपि रागात् गलितं न लक्षितम् इत्यादौ व्यङ्ग्येन अनुगतं वाच्यमेव प्राधान्येन प्रतीयते। समारोपितनायिका नायकव्यवहारयोः निशाशशिनोः एव वाक्यार्थत्वात् समुद्धृते पद्ये निशानायिकयोः समासोक्त्या वर्णनमस्ति। अत्र एकार्थो निशापक्षे द्वितीयश्च नायिकापक्षे विद्यते। निशापक्षे उपोढो धृतो रागः संध्या अरुणिमा येन उपोढरागः तेन शशिना चन्द्रमसा विलोला अस्थितं भासमानाः तारकाः यत्र तादृशं निशायाः मुखं प्रदोषकालरूपं तथा तेन प्रकारेण गृहीतम् उद्दीपितं यथा पुरोऽपि प्राच्यामपि रागात् उदयारुण्यात् गलितं विनष्टं समस्तम् अखिलं तिमिरांशुकं तमः पटलं तया निशया जनैर्वा न लक्षितं नावलोकितं। नायिकापक्षे उपोढो रागः प्रेम येन तेन नायकेन विलोलाः विभ्रमेण चञ्चलाः तारकाः कनीनिकाः यत्र तादृशं नायिकायाः मुखम् आननं तथा गृहीतं चुम्बितुम् आत्तं यथा पुरोऽपि समक्षम् अपि रागात् प्रेमोद्रेकात् गलितं पतितं समस्तं सम्पूर्णं तिमिरांशुकं नीलशाटिका तया नायिकया न लक्षितं नावलोकितम्। अत्र व्यङ्ग्यार्थेन संगतो वाच्य एव प्राधान्यं प्राप्नोति। यतोहि नायकनायिका व्यवहारः अत्र व्यङ्ग्यः वाच्यश्चास्ति शृङ्गारविभावनरूपं निशावर्णनं। व्यङ्ग्यो यो नायकनायिका व्यवहारः स वाच्यं निशावर्णनं संस्करोति अतः तस्य अलङ्कारतां प्राप्नोति। ततो विशिष्टतया शोभमानात् विभावीभूतात् वाच्यात् रसनिष्यन्दः शृङ्गाररसप्रतीतिः तदेवाह वृत्तौ समारोपित इत्यादिना निशाशशिनौ एव अत्र वाक्यार्थरूपौ तयोः एव वर्णनम् अभिहितं तदेव प्रधानं। नायिका नायकव्यवहारस्तु तत्र आरोप्यते केवलं वाच्यालङ्करणाय। एवमेव आक्षेपालङ्कारेपि सत्यपि व्यङ्ग्ये प्राधान्यं वाच्यस्य एव भवति। यथा वृत्तौ आक्षेपेपि व्यङ्ग्यविशेषाक्षेपिणः अपि वाच्यस्य एव चारुत्वं प्राधान्येन वाक्यार्थे आक्षेपसामर्थ्यात् एव जायते। तथा हि तत्र शब्दापारूढो विशेषाभिधानेच्छया प्रतिषेधरूपो यः आक्षेपः स एव व्यङ्ग्यविशेषम् आक्षिपन् मुख्यं काव्यशरीरं चारुत्वोत्कर्षनिबन्धना हि वाच्यव्यङ्ग्ययोः प्राधान्यविवक्षा। यथा अनुरागवती संध्या दिवसस्तत्पुरःसरः अहो दैवगतिः कीदृक् तथापि न समागमः। अत्र सत्यामपि व्यङ्ग्यप्रतीतौ वाच्यस्य एव चारुत्वम् उत्कर्षवत् इति तस्य एव प्राधान्यविवक्षा। यथा च दीपक अपहनुत्यादौ व्यङ्ग्यत्वेन उपमायाः प्रतीतौ अपि प्राधान्येन अविवक्षितत्वान् न तया व्यपदेशः तद्वत् अत्रापि द्रष्टव्यम्। आक्षेपालङ्कारे अपि वक्तुम् इष्टस्य वाच्यरूपतां निषिध्य व्यङ्ग्यरूपता स्वीक्रियते। तथापि चारुत्वं प्राधान्यं व्यङ्ग्याक्षेपरूपस्य विवक्षितनिषेधरूपो वाच्यस्य एव अतएव वाक्यार्थः अपि प्राधान्येन आक्षेप उक्तिरूपवाच्यार्थ सामर्थ्यादेव ज्ञायते। यदा वाच्ये चारुत्वम् अधिकं तदा वाच्यस्य यदा व्यङ्ग्ये चारुत्वम् अधिकम् अतएव वाक्यार्थः अपि प्राधान्येन आक्षेप उक्तिरूपवाच्यार्थ सामर्थ्यादेव ज्ञायते। यदा व्यङ्ग्ये चारुत्वम् अधिकं तदा व्यङ्ग्यस्य प्राधान्यं विवक्षितं भवति। तत्र उदाहरणम् अनुरागवती इति
यद्यपि संध्या अनुरागवती लौहित्यमयी दिवसश्च तस्याः पुरःसरः अग्रे स्थितः अस्ति। अहो आश्चर्यं, कीदृक् विलक्षणा दैवगतिः यत् तथापि तयोः समागमः सम्मेलनं न भवति। अत्र कार्यलिङ्गविशेषणैः प्रस्तुते सन्ध्यादिवसरूपे वस्तुनि अप्रस्तुतनायिकानायकव्यवहारस्य आरोपः। अयमेव उपमानस्य सामर्थ्यात् आरोपाकर्षणं व्यञ्जनं वा। अत्र नायकरूपव्यङ्ग्यापेक्षया आरोपित तद्वृत्त्यसन्ध्या दिवसात्मकवाच्यस्य एव चारुत्वम्। अतो व्यङ्ग्यार्थे सत्यपि वाच्यस्य एव प्राधान्यं। यथा च दीपके अपहनुतौ चोपमायाः उपमानोपमेयभावस्य व्यङ्ग्यत्वेन प्रतीतौ बोधेपि तत्र चारुत्वं वाच्यरूपदीपनकृतम् एवं वाच्यरूप अपहनुतिकृतमेव तिष्ठति। तत्र प्राधान्यं तयो एव। अनुक्तनिमित्ततायां विशेषोक्तौ अपि आहूतोऽपि सहायैर् ओमित्युक्त्वा विमुक्तनिद्रोऽपि गन्तुमनायपि पथिकः संकोचं नैव शिथिलयति इत्यादौ व्यङ्ग्यस्य प्रकरणसामर्थ्यात् प्रतीतिमात्रं, न तु तत्प्रतीतिनिमित्ता काचित् चारुत्वनिष्पत्तिः इति न प्राधान्यम्। तत्र विशेषोक्तेः उक्तनिमित्त अचिन्त्यनिमित्ताख्य रूपभेदद्वये अपि व्यङ्ग्यस्य सत्त्वात् यत् तदवधीर्य तृतीयं भेदम् आलोचयति। अनुक्तनिमित्तायाम् इति आहूतोऽपि आकारितोऽपि सः गन्तुं सहायैः सहचरैः ओम् इत्युक्त्वा तेषाम् आवाहनं स्वीकृत्य विमुक्तनिद्रोऽपि त्यक्तनिद्रोऽपि तथा गन्तुमनाः प्रस्थातु कामोऽपि पथिकः प्रवासी विरही संकोचं नेत्र गात्राकुञ्चनं नैव शिथिलयति त्यजति। अत्र हेतूनां सत्त्वेपि संकोचशिथिलीकरणकार्यस्य अभावो वाच्यरूपेण उक्तः। तस्य निमित्तं पुनः शीतार्तिवशात् स्वप्ने कान्तासमागमो वा स्यात्। तत्सर्वथा व्यङ्ग्यमेव, किन्तु तद्व्यङ्ग्यप्रतीतौ न काचित् चारुता, अपितु शिथिलयति इत्येवं भूते विशेषोक्तिभाग एव व्यङ्ग्यनिमित्तः। अतो न व्यङ्ग्यस्य प्राधान्यं। पर्यायोक्तेऽपि यदि प्राधान्येन व्यङ्ग्यत्वं तद्भवतु नाम तस्य ध्वनौ अन्तर्भावः, न तु ध्वनेः तत्र अन्तर्भावः। तस्य महाविषयत्वेन अङ्गित्वेन प्रतिपादयिष्यमाणत्वात् न पुनः पर्यायोक्ते भामहोदाहृतसदृशे व्यङ्ग्यमेव प्राधान्यम्। वाच्यस्य तत्र उपसर्जनीभावेन अविवक्षितत्वात्। भामहस्य उदाहृते पद्ये गृहे स्वध्वसु वा नान्नं भुजमहे यदधीतिनः विप्रा न भुञ्जते तच्च रसदाननिवृत्तये। भवनेषु मार्गेषु वा न अन्नं खादामो वयं, यदन्नम् अधीतिनो ब्राह्मणाः न खादन्ति। तत् कथमिति रसदाननिवृत्तये, रसस्य विषयस्य दानस्य निवृत्तये मुक्तये। अत्र भगवतो वचनं व्यङ्ग्यं, येन विषदानं न भवेत्, किन्तु अत्र रसदाननिवृत्तये इति कथने वाच्यार्थमाध्यमेनापि कथितम्। अतः अत्र वाच्यस्य एव प्राधान्यं, नात्र व्यङ्ग्यस्य चारुत्वं न च प्राधान्यम्। अपहनुति दीपकयोः पुनर्वाच्यस्य प्राधान्यं, व्यङ्ग्यस्य च अनुयायित्वं प्रसिद्धमेव। अपहनुति दीपकनामकयोः अलङ्कारयोः तु वाच्यार्थ एव प्रधानः। व्यङ्ग्योऽर्थः पुनः उपमारूपो वाच्यस्य एव अनुयायी अनुगतः इति सर्वविदितमेव। इदानीं विषयसङ्ग्रहः प्रस्तूयते। एवं प्रकारेण षष्ठकारिकातः त्रयोदशीं कारिकां यावत् ध्वनेः स्वरूपं तेन प्रतिपादितं। ये च ध्वनेः अभाववादिनः, अन्तर्भाववादिनः, अलक्षणीयतावादिनः तेषां मतम् उपस्थाप्य सर्वथा खण्डितं। समासोक्त्याद्यलङ्काराणाम् उदाहरणानि प्रस्तूय
तत्र व्यङ्ग्यार्थः वाच्यार्थात् भिन्नः कथमिति प्रदर्शितम्। अस्मिन् प्रसङ्गे संक्षेपतः निरूपयितुं वृत्तिकारेण काचन कारिकाः अपि प्रस्तुताः। तदयमत्र संक्षेपः इति कृत्वा व्यङ्ग्यस्य प्राधान्यं वाच्यमात्रानुयायिनः समासोक्त्यादयस्तत्र वाच्यालङ्कृतयः स्फुटाः। व्यङ्ग्यस्य प्रतिभामात्रे वाच्यार्थानुगमेऽपि वा न ध्वनिर्यत्र वा तस्य प्राधान्यं न प्रतीयते। तत्परावेव शब्दार्थौ यत्र व्यङ्ग्यं प्रतिष्ठितौ ध्वनिः स एव विषयो मन्तव्यः संकरोज्झितः। यत्र काव्ये वाच्यमात्रानुयायिनो वाच्यमेवोपकुर्वाणस्य व्यङ्ग्यस्य अप्राधान्यं तत्र समासोक्त्यादयोः वाच्यालङ्कृतयः अर्थालङ्काराः स्फुटाः। एवञ्च व्यङ्ग्यस्य प्रतिभामात्रे आभासमात्रे यथा उपमादौ वाच्यार्थानुगमे वाच्यार्थानुसारेण यथा समासोक्त्यादौ च सति किञ्च यत्रापि तस्य व्यङ्ग्यस्य प्राधान्यं न प्रतीयते तत्र सर्वत्र ध्वनिः न भवति इत्यर्थः। तर्हि कुत्र ध्वनिर्भवति इति आकाङ्क्षायाम् आह यत्र काव्ये शब्दार्थौ व्यङ्ग्यं प्रति स्थितौ व्यङ्ग्यं प्राधान्येन प्रत्यायन्तौ स्थितौ स एव संकरेण अलङ्कारामिश्रणेन उज्झितो रहितः ध्वनेः विषयो मन्तव्यः तत् काव्यमेव ध्वनिकाव्यम् इति मन्तव्यम् इत्याशयः। अर्थात् यत्र व्यङ्ग्यार्थस्य प्राधान्यं भवति तत्रैव ध्वनिकाव्यं भवति। यत्र व्यङ्ग्यार्थः वाच्यार्थस्य उपकारकः भवति तत्र ध्वनिकाव्यं न भवति इति तात्पर्यम्। धन्यवादः।